ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः। ब्रह्मत्वे सृजते विश्वं स्थितौ पालयते नमः। रुद्ररूपाय कल्पान्ते नमस्तुभ्यं त्रिमूर्तये। देवा यक्षासुरा सिद्धा नागा गन्धर्व किन्नरा पिशाचा राक्षसाश्चैव मनुष्या पशवश्च ये। पक्षिणस्थावराश्चैव पिपीलिकसरीसृपा भूम्यापोऽग्निर्नभो वायु शब्दस्पर्शस्तथा रसः। रूपं।